अथ श्रीललितास्तवरत्नं ध्यानम्। आदिमरसावलम्बाम् अनिदं प्रथमोक्तिवल्लरीकलिकाम् आब्रह्मकीटजननीम् अन्तःकलयामि सुन्दरीमनिशम्। नतजनसुलभाय नमो नालीकसनाभिलोचनाय नमः। नन्दितगिरिशाय नमो महसेनवनीपपाटलाय नमः। पवनमयी पावकमयी क्षोणीमयी गगनमयी कृपीटमयी रविमयी शशिमयी दिङ्मयी समयमयी प्राणमयी शिवे पाहि। कालिकपालिनि शूलिनि भैरवि मातङ्गि पञ्चमि त्रिपुरे वाग्देवि विन्ध्यवासिनि बाले भुवनेशि पालय चिरं माम्। अथ स्तोत्रम्। वन्दे गजेन्द्रवदनं वामाङ्कारूढवल्लभाश्लिष्टं कुङ्कुमपरागशोणं कुवलयिनीचारकोरकापीडं। स जयति सुवर्णशैलः सकलजगच्चक्रसङ्घटितमूर्तिः काञ्चननिकुञ्जवाटी कन्दलदमरी प्रपञ्चसङ्गीतः। हरिहयनैरुतमारुत हरितामन्तेष्वस्थितं तस्य विनुमस्सानुत्रितयं विधिहरिगौरीशविष्टपाधारम्। मध्ये पुनर्मनोहर रत्नरुचिस्तबकरञ्जितदिगन्तम् उपरि चतुश्शतयोजनम् उत्तुङ्गशृङ्गं पुङ्गवमुपासे। तत्र चतुश्शतयोजन परिणाहं देवशिल्पिना रचितं नानासालमनोज्ञं नमाम्यहं नगरमादिविद्यायाः। प्रथमं सहस्रपूर्वक षट्शतसङ्ख्याकयोजनं परितः वलयीकृतस्वगात्रं वरणं शरणं व्रजाम्ययोरूपम्। तस्योत्तरे समीरण योजनदूरे तरङ्गितच्छायः घटयतु मुदं द्वितीयो घण्टास्वनसारनिर्मितः सालः। उभयोरन्तरसीमणि उद्दामभ्रमररञ्जितोदारम् उपवनमुपास्महे वयम् ऊरीकृतमन्दमारुतस्यन्दम्। आलिङ्ग्य भद्रकालीम् आसीनस्तत्र हरिशिलाश्यामां मनसि महाकालो मे विहरतु मधुपानविभ्रमन्नेत्रः। तार्तीयीको वर्णः तस्योत्तरसीम्नि वातयोजनतः ताम्रेण रचितमूर्तिः तनुतादाचन्द्रतारकं भद्रम्। मध्ये तयोश्च मणिमय पल्लवशाखा प्रसूनपक्ष्मलितां कल्पानोकहवाटीं कलये मकरन्दपङ्किलावालां। तत्र मधुमाधवश्री तरुणीभ्यां तरलदृक्चकोराभ्याम् आलिङ्गितोऽवतान्माम् अनिशं प्रथमर्तुरातपुष्पास्त्रः। नमत तदुत्तरभागे नाकिपथोल्लङ्घिशृङ्गसङ्घातं सीसाकृतिं तुरीयं सितकिरणालोकनिर्मलं सालम्। सालद्वयान्तराले सरलालिकपोतचाटुसुभगायां सन्तानवाटिकायां सक्तं चेतोऽस्तु सततमस्माकं। तत्र तपनादिरुक्षः साम्राज्ञी चरणसान्द्रितस्वान्तः शुक्रशुचिश्रीसहितो ग्रीष्मर्तुर्दिशतु कीर्तिमाकल्पम्। उत्तरसीमणि तस्य उन्नतशिखरोत्कम्पिहाटकपताकः प्रकटयतु पञ्चमोणः प्राकारः कुशलमारकूटमयः। प्राकारयोश्च मध्ये पल्लवितान्यभृतपञ्चमोन्मेषा हरिचन्दनद्रुवाटी हरतादामूलमस्मदनुतापम्। तत्र नभश्रीमुख्यैः तरुणीवर्गैः समन्वितः परितः वज्राटहासमुखरो वाञ्छापूर्तिं तनोतु वर्षर्तुः। मारुतयोजनदूरे महनीयस्तस्य च उत्तरे भागे भद्रं कृषिष्टषष्ठः प्राकारः पञ्चलोकधातुमयः। अनयोर्मध्ये सन्ततम् अङ्कुरदिव्यकुसुमगन्धायां मन्दारवाटिकायां मानसमङ्गीकरोतु मे विहृतिम्। तस्यामिशोर्जलक्ष्मी तरुणीभ्यां शरदृतुः सदा सहितः अभ्यर्चयन् सजीयात् अम्बा मामोदमेदुरैः कुसुमैः। तस्यर्षिसङ्ख्ययोजनदूरे देदीप्यमानशृङ्गौघः कलधौतकलितमूर्तिः कल्याणं दिशतु सप्तमः सालः। मध्ये तयोर्मरुत्पथ लङ्घितविटपाग्रविरुतकलकण्ठा श्रीपारिजातवाटी श्रियमनिशं दिशतु शीतलोद्देशा। तस्यामतिप्रियाभ्यां सखखेलन् सहसहस्य लक्ष्मीभ्यां सामन्तो जशकेतोः हेमन्तो भवतु हेमवृद्ध्यै नः। उत्तरतस्तस्य महान् उद्भटहुतभुक्षि स्वारुणमयूकः तपनीयखण्डरचितः तनुतादायुष्यमष्टमो वर्णः। कादम्बविपिनवाटीम् अनयोर्मध्यभुवि कल्पितावासां कलयामि सूनकोरक कन्दलितामोदतुन्दिलसमीराम्। तस्यामतिशिशिराकृतिः आसीनस्तपतपस्य लक्ष्मीभ्यां शिवमनिशं कुरुतान्मे शिशिरर्तुः सततशीतलदिगन्तः। तस्यां कदम्बवाट्यां तत्प्रसवामोदमिलितमधुगन्धं सप्तावरणमनोज्ञं शरणं समुपैमि मन्त्रिणी शरणं। तत्रालये विशाले तपनीया रचिततरलसोपाने माणिक्यमण्डपान्तः महिते सिंहासने मणिकचिते बिन्दुत्रिपञ्चकोण द्विपनृपवसुवेददलकुरे गाढ्ये चक्रे सदा निविष्टां षष्ट्यष्टत्रिंशदक्षरेशानीं तापिञ्च मे चकाभां तालीदलघटितकर्णताटङ्कां ताम्बूलपूरितमुखीं ताम्राधरबिम्बदृष्टदरहासां। कुङ्कुमपङ्किलदेहां कुवलयजीवातुशावकावतंसां कोकणदशोणचरणां कोकिलनिक्वाणकोमलालापां वामाङ्गगलितचूलीं वनमाल्यकदम्बमालिकाभरणां मुक्ताललन्तिकाञ्चित मुग्धालिकमिलितचित्रकोदारां करविधृतकीरशावक कलनिनदव्यक्तनिखिलनिगमार्थां वामकुचसङ्गिवीणा वादनसौख्यार्धमीलिताक्षियुगाम् आपाटलां शुकधराम् आदिरसोन्मेषवासितकटाक्षाम् आम्नायसारगुलिकाम् आद्यां सङ्गीतमातृकां वन्दे। तस्य च सुवर्णसालस्य उत्तरतस्तरुणकुङ्कुमच्छायः शमयतु मम सन्तापं सालो नवमः स पुष्परागमयः। अनयोरन्तरवसुधाः प्रणुमः प्रत्यग्रपुष्परागमयीः सिंहासनेश्वरीम् अनुचिन्तननिस्तन्द्रसिद्धनीरन्ध्राः। तत्सालोत्तरदेशे तरुणजपाकिरणधोरणीशोणः प्रशमयतु पद्मराग प्राकारो मम पराभवं दशमः। अन्तरभूकृतवासान् अनयोरपनीतचित्तवैमद्यान् चक्रेशीपदभक्तां चारणवर्गानहर्निशं कलये। सारङ्गवाहयोजनदूरे असङ्घटितकेतनस्तस्य गोमेदकेन रचितः गोपायतु मां समुन्नतः सालः। वप्रद्वयान्तरोर्व्यां वटुकैर्विविधैश्च योगिनी बृन्दैः सततं समर्चितायाः सङ्कर्षिण्याः प्रणौमि चरणाब्जम्। तापसयोजनदूरे तस्य समुत्तुङ्गगोपुरोपेतः वाञ्छापूर्त्यै भवतात् वज्रमणिनिकरनिर्मितो वप्रः। वरणद्वितयान्तरतः वासजुषो विहितमधुरसास्वादाः रम्भादिविबुधवेश्याः रचयन्तु महान्तमस्मदानन्दम्। तत्र सदा प्रवहन्ति तटिनी वज्राभिधा चिरं जीयात् चटुलोर्मिजालनृत्यत् कलहंसीकुलकलक्वणितपुष्टा। रोधसि तस्या रुचिरे वज्रेशी जयति वज्रभूषाढ्या वज्रप्रदानतोषित वज्रिमुखत्रिदशविनुतचारित्रा। तस्योदीच्यां हरिति स्तबकितसुषमावलीढवियदन्तः वैडूर्यरत्नरचितः वैमल्यं दिशतु चेतसो वर्णः। अधिमध्यमेतयोः पुनरम्बाचरणावलम्बितस्वान्तां कार्कोटकादिनागान् कलयामः किञ्च बलिमुखान्दनुजान्। गन्धवः सङ्ख्ययोजनदूरे गगनोर्ध्वजाङ्घिकस्तस्य वासवमणिप्रणीतो वर्णः वर्धयतु वैदुषीं विशदाम्। मध्यक्षोण्यामनयोः महेन्द्रनीलात्मकानि च सरांसि शातोदरी सहायान् भूपालानपि पुनः पुनः प्रणुमः। आशुगयोजनदूरे तस्योर्ध्वं कान्तिधवलितदिगन्तः मुक्ताविरचितगात्रः मुहुरस्माकं मुदे भवतु वप्रः। आवृत्योरधिमध्यं पूर्वस्यां दिशि पुरन्दर श्रीमान् अभ्रमुविटाधिरूढः विभ्रममस्माकमनिशमातनुतात्। तत्कोणे व्यजनसृक् तोमरपात्रसृवाण्णशक्तिधरः स्वाहा स्वधा समेतः सुखयतु मां हव्यवाहनः सुचिरम्। दक्षिणदिगन्तराले दण्डधरो नीलनीरदच्छायः त्रिपुरापदाब्जभक्त स्थिरयतु मम निखिलमंहसां निकरम्। तस्यैव पश्चिमायां दिशि दलितेन्दीवरप्रभाश्यामः खेटासि यष्टिधारी खेदानपनयतु यातु धानो मे। तस्यावुत्तरदेशे धवलाङ्गो विपुलझषवरारूढः पाशायुधातपाणिः पाशी विदलयतु पाशजालानि। वन्दे तदुत्तरहरित्कोणे वायुं च मूरुवरवाहं कोरकिततत्त्वबोधान् गोरक्षप्रमुखयोगिनोऽपि मुहुः। तरुणीरिडा प्रधानास्तिस्रः वातस्य तस्य कृतवासाः प्रत्यग्रकापिशायन पाणपरिभ्रान्तलोचनाः कलये। तल्लोकपूर्वभागे धनदं ध्यायामि शेवधिकुलेशम् अपि माणिभद्रमुख्यान् अम्बाचरणावलम्बिनो यक्षान्। तस्यैव पूर्वसीमनि तपनीया रचितगोपुरे नगरे कात्यायनी सहायं कलये शीतांशुखण्डचूडालम्। तत्पुरषोडशवर्णस्थलभाजः तरुणचन्द्रचूडालान् रुद्राध्याये पठितान् रुद्राणि सहचरान् भजे रुद्रान्। पवमानसङ्ख्ययोजनदूरे बालतृणमेचकस्तस्य सालो मरकतरचितः सम्पदमचलां श्रियं च पुष्णातु। आवृत्तियुग्मान्तरतः हरितमणिनिवहमेचके देशे हाटकतालीविपिनं हालाघटघटितविटपमाकलये। तत्रैव मन्त्रिणी गृह परिणाहं तरलकेतनं सदनं मरकतसौधमनोज्ञं दद्यादायुंषि दण्डनाथायाः। सदने तत्र हरिण्मणि सङ्घटिते मण्डपे शतस्तम्भे कार्तस्वरमयपीठे कनकमयाम्बुरुहकर्णिकामध्ये बिन्दुत्रिकोणवर्तुल षडस्रवृत्तद्वयान्विते चक्रे सञ्चारिणी दशोत्तरशतार्णम् अनुराजकमलकलहंसी कोलवदना कुशेशयनयना कोकारिमण्डितशिखण्डा सन्तप्तकाञ्चनाभा सन्ध्यारुणचेलसंवृतनितम्बा हलमुसलशङ्खचक्र अङ्कुशपाशाभयवरस्फुरितहस्ता कूलङ्कषानुकम्पा कुङ्कुमजम्बालितस्तनाभोगा धूर्तानामतिधूरा वार्ताशेषावलग्नकमनीया। आर्ताली शुभदात्री वार्ताली भवतु वाञ्छितार्थाय। तस्याः परितो देवीः स्वप्नेष्युन्मत्तभैरवी मुख्याः प्रणमत जम्भिन्याद्याः भैरववर्गांश्च हेतुकप्रमुखान्। पूर्वोक्तसङ्ख्ययोजनदूरे पूयांशुपाटलस्तस्य विद्रावयतु मदार्तिं विद्रुमसालो विशङ्कटद्वारः। आवरणयोरहर्निशम् अन्तर्भूमौ प्रकाशशालिन्याम् आसीनमम्बुजासनम् अभिनवसिन्दूरगौरमहमीडे। वरणस्य तस्य मारुतयोजनतः विपुलगोपुरद्वारः सालो नानारत्नैः सङ्घटिताङ्गः कृषिष्टमदभीष्टम्। अन्तरकक्ष्यामणयोः अविरलशोभापि चण्डिलोद्देशां माणिक्यमण्डपाख्यां महतीमधिहृदयमनिशमाकलये। तत्र स्थितं प्रसन्नं तरुणतमालप्रवालकिरणाभं कर्णावलम्बिकुण्डल कन्दलिताभीषु कवचितकपोलं शोणाधरं शुचिस्मितं येणाङ्कवदनमेधमानकृपं मुग्धैणमदविशेषक मुद्रितनिटिलेन्दुरेखिकारुचिरं नालीगदलसहोदर नयनाञ्चलघटितमनसि जाकूतं कमलाकठिनपयोधर कस्तूरीगुसृणपङ्किलोरस्कं चाम्पेयगन्धिकैश्यं शम्पासब्रह्मचारिकौशेयं श्रीवत्सकौस्तुभधरं श्रितजनरक्षाधुरीणचरणाब्जं कम्बुसुदर्शनविलसत् करपद्मं कण्ठलोलवनमालं मुचुकुन्दमोक्षफलदं मुकुन्दमानन्दकन्दमवलम्बे। तद्वरणोत्तरभागे तारापतिबिम्बचुम्बिनिजशृङ्गः विविधमणिगणघटितः वितरतु सालो विनिर्मलां धिषणां। प्राकारद्वितयान्तरकक्ष्यां पृथुरत्ननिकरसङ्कीर्णां नमत सहस्रस्तम्भकमण्डप नाम्नादिविश्रुतां भुवने। प्रणुमस्तत्र भवानी सहचरमीशानमिन्दुखण्डधरं शृङ्गारनायिकाम् अनुशीलनभाजोऽपि भृङ्गिनन्दिमुखान्। तस्यै नवाहयोजनदूरे वन्दे मनोमयं वप्रम् अङ्कुरन्मणिकिरणाम् अन्तरकक्ष्याञ्च निर्मलामणयोः। तत्रैवामृतवापीं तरलतरङ्गावलीढतटयुग्मां मुक्तामयकलहंसी मुद्रितकणकारविन्दसन्दोहां शक्रोपलमयभृङ्गी सङ्गीतोन्मेषघोषितदिगन्तां काञ्चनमयाङ्गविलसत् कारण्डवषण्डताण्डवमनोज्ञां कुरुविन्दात्मकहल्लक कोरकसुषमासमूहपाटलितां कलये सुधास्वरूपां कन्दलितामन्दकैरवामोदां। तद्वापिकान्तराले तरले मणिपोतसीम्नि विहरन्तीं सिन्दूरपाटलाङ्गीं सितकिरणाङ्कुरकल्पितवतंसां पर्वेन्दुबिम्बवदनां पल्लवशोणाधरस्फुरितहासां कुटिलकबरीं कुरङ्गी शिशुनयनां कुण्डलस्फुरितगण्डां निकटस्थपोतनिलयाः शक्तिशयविधृतहेमशृङ्गजलैः परिषिञ्चन्तीं परितः तारां तारुण्यगर्वितां वन्दे। प्रागुक्तसङ्ख्ययोजनदूरे प्रणमामि बुद्धिमयसालम् अनयोरन्तरकक्ष्याम् अष्टापदपुष्टमेदिनीं रुचिरां कादम्बरीनिधानां कलयाम्यानन्दवापिकां तस्यां शोणाश्मनिवहनिर्मित सोपानश्रेणिशोभमानतटीं माणिक्यतरणिनिलयां मध्ये तस्यामदारुणकपोलाम् अमृतेशीत्यभिधानाम् अन्तःकलयामि वारुणीं देवीं। सौवर्णकेनिपातनहस्ताः सौन्दर्यगर्विता देव्यः तत्पुरतस्थितिभाजः वितरन्त्वस्माकमायुषां वृद्धिम्। तस्य पृषदश्वयोजनदूरे अहङ्कारसालमतितुङ्गं वन्दे तयोश्च मध्ये कक्ष्यां वलमानमलयपवमानां विनुमो विमर्शवापीं सौषुम्नसुधास्वरूपिणीं तत्र वेलातिलङ्घ्यवीची कोलाहलभरितकूलवनवाटीं। तत्रैव सलिलमध्ये तापिञ्छदलप्रपञ्चसुषमाभां श्यामलकञ्चुकलसितां श्यामाविटबिम्बडम्बरहरास्याम् आभुग्नमसृणचिल्ली हसितायुग्मशरकार्मुकविलासां मन्दस्मिताञ्चितमुखीं मणिमयताटङ्कमण्डितकपोलां कुरुविन्दतरणिनिलयां कुलाचलस्पर्धिकुचनमन्मध्यां कुङ्कुमविलिप्तगात्रीं कुरुकुल्लां मनसि कुर्महे सततम्। तत्सालोत्तरभागे भानुमयं वप्रमाश्रये दीप्तं मध्यं च विपुलमनयोः मन्ये विश्रान्तमातपोद्गारम्। तत्र कुरुविन्दपीठे तामरसे कनककर्णिकाघटिते आसीनमरुणवाससम् अम्लानप्रसवमालिकाभरणं चक्षुष्मती प्रकाशनशक्तिः छाया समारचितकेलिं माणिक्यमुकुटरम्यं मन्ये मार्ताण्डभैरवं हृदये। इन्दुमयसालमीडे तस्योत्तरतस्तुषारगिरिगौरम् अत्यन्तशिशिरमारुतम् अनयोर्मध्यं च चन्द्रिकोद्गारम्। तत्र प्रकाशमानं तारानिकरैश्च परिष्कृतोद्देशम् अमृतमयकान्तिकन्दलम् अन्तः कलयामि कुन्दसितमिन्दुम्। शृङ्गारसालमीडे शृङ्गोल्लसितं तदुत्तरे भागे मध्यस्थले तयोरपि महितां शृङ्गारपूर्विकां परिखां। तत्र मणिनौ स्थिताभिः तपनीया रचितशृङ्गहस्ताभिः शृङ्गारदेवताभिः सहितं परिकाधिपं भजे मदनम्। शृङ्गारवर्णवर्यस्योत्तरतः सकलविबुधसंसेव्यं चिन्तामणिगणरचितं चिन्तां दूरीकरोतु मे सदनम्। मणिसदनसालयोरधिमध्यं दशतालभूमिरुहदीर्घैः पर्णैः सुवर्णवर्णैर्युक्तां काण्डैश्च योजनोत्तुङ्गैः मृदुलैस्तालीपञ्चकमानैः मिलिताञ्च केसरकदम्बैः सन्ततगलितमरन्दस्रोतः निर्यन्मिलिन्दसन्दोहाम्। पाटीरपवनबालक धाटी निर्यत्परागपिञ्जरितां कलहंसीकुलकलकल कूलङ्कषनिनदनिचयकमनीयां पद्माटवीं भजामः परिमलकल्लोलपक्ष्मलोपान्ताम्। देवर्घ्यपात्रधारी तस्याः पूर्वदिशि दशकलायुक्तः वलयितमूर्तिर्भगवान् वह्निक्रोशोन्नतश्चिरं पायात्। तत्राधारे देव्याः पात्रीरूपः प्रभाकर श्रीमान् द्वादशकलासमेतो ध्वान्तं मम बहुलमान्तरं भिन्द्यात्। तस्मिन् दिनेशपात्रे तरङ्गितामोदममृतमयमर्घ्यं चन्द्रकलात्मकममृतं सान्द्रीकुर्यादमन्दमानन्दम्। अमृते तस्मिन्नभितः विहरन्त्यो विविधमणितरणिभाजः षोडशकलासुधांशोः शोकादुत्तारयन्तु मामनिशम्। तत्रैव विहृतिभाजः धातृमुखानां च कारणेशानां सृष्ट्यादिरूपिकास्ताः शमयन्त्वकिला कलाश्च सन्तापम्। कीनाशवरुणकिन्नर राजदिगन्तेषु रत्नगेहस्य कलयामि तान्यजस्रं कलयन्त्वायुष्यमर्घ्यपात्राणि। पात्रस्थलस्य पुरतः पद्मारमणविधि पार्वतीशानां भवनानि शर्मणेनो भवन्तु भासा प्रदीपितजगन्ति। सदनस्यानलकोणे सततं प्रणमामि कुण्डमाग्नेयं तत्र स्थितं च वह्निं तरलशिखाजटिलमम्बिकाजनकम्। तस्यासुरदिशि तादृश रत्नपरिस्फुरितपर्वनवकाढ्यं चक्रात्मकं शताङ्गं शतयोजनमुन्नतं भजे दिव्यम्। तत्रैव दिशि निषण्णं तपनीयध्वजपरम्पराश्लिष्टं रथमपरं च भवान्याः रचयामो मनसि रत्नमयचूडम्। भवनस्य वायुभागे परिष्कृतो विविधवैजयन्तीभिः रचयतु मुदं रथेन्द्रः सचिवेशान्या समस्तवन्द्यायाः। कुर्मोदिहृदयमनिशं क्रोडास्याया शताङ्कमूर्धन्यं रुद्रदिशि रत्नधाम्नो रुचिरफलाका प्रपञ्चकञ्चुकितम्। परितो देवी धाम्नः प्रणीतवासा मनुस्वरूपिण्यः कुर्वन्तु रश्मिमालाकृतयः कुशलानि देवतानिखिलाः। प्राग्द्वारस्य भवानी धाम्नः पार्श्वद्वया रचितवासे मातङ्गी किटिमुख्यौ मणिसदने मनसि भावयामि चिरम्। योजनयुगलाभोगा तत्क्रोशपरिणाहयैव भिद्या च चिन्तामणिगृहभूमिः जीयादाम्नायमयचतुर्द्वारा। द्वारे द्वारे धाम्नः पिण्डीभूता नवीनबिम्बाभाः विदधतु विपुलां कीर्तिं दिव्यालौहित्यसिद्धयो देव्यः। मणिसदनस्यान्तरतः महनीये रत्नवेदिकामध्ये बिन्दुमयचक्रमीडे पीठानामुपरि विरचितावासम्। चक्राणां सकलानां प्रथममधःसीमफलकवास्तव्याः अणिमादिसिद्धयो माम् अवन्तु देवी प्रभास्वरूपिण्यः। अणिमादिसिद्धिफलकस्योपरि हरिणाङ्कखण्डकृतचूडाः भद्रं पक्ष्मलयन्तु ब्राह्मी प्रमुखाश्च मातरोऽस्माकं। तस्योपरि मणिफलके तारुण्योत्तुङ्गपीनकुचबाराः संक्षोभिनी प्रधाना भ्रान्तिं विद्रावयन्तु दशमुद्राः। फलकत्रयस्वरूपे पृथुले त्रैलोक्यमोहणे चक्रे दीव्यन्तु प्रकटाख्याः तासां कर्त्रीं च भगवती त्रिपुरा। तदुपरि विपुले धिष्ण्ये तरलदृशस्तरुणकोकणदभासः कामाकर्षिण्याद्याः कलये देवी कलाधरशिखण्डाः। सर्वाशा परिपूरकचक्रेऽस्मिन् गुप्तयोगिनी सेव्याः त्रिपुरेशी मम दुरितं तुद्यात्कण्ठावलम्बिमणिहारा। तस्योपरि मणिपीठे ताम्राम्भोरुहदलप्रभाषोणाः ध्यायाम्यनङ्गकुसुमा प्रमुखा देवीश्च विधृतकूर्पासाः। संक्षोभकारकेऽस्मिंश्चक्रे श्रीत्रिपुरसुन्दरी साक्षात् गोप्त्री गुप्तराख्याः गोपायतु मां कृपार्द्रया दृष्ट्या। संक्षोभिनी प्रधाना शक्तिः तस्योर्ध्ववलयकृतवासाः आलोलनीलवेणीः अन्तः कलयामि यौवनोन्मत्ताः। सौभाग्यदायकेऽस्मिंश्चक्रे श्रीत्रिपुरवासिनी जीयात् शक्तिश्च सम्प्रदायाभिधाः समस्ता प्रमोदयन्त्वनिशम्। मणिपीठोपरि तासां महति चतुर्हस्तविस्तृते वलये सन्ततविरचितवासाः शक्तिः कलयामि सर्वसिद्धिमुखाः। सर्वार्थसाधकाख्ये चक्रे मुष्मिन् समस्तफलदात्री त्रिपुरा श्रीर्मम कुशलं दिशतादुत्तीर्णयोगिनी सेव्या। तासां निलयस्योपरिधिष्ण्ये कौसुम्भकञ्चुकमनोज्ञाः सर्वज्ञाद्या देव्यः सकलाः सम्पादयन्तु मम कीर्तिं। चक्रे समस्तरक्षाकरणान्यस्मिन् समस्तजनसेव्यां मनसि निगर्भासहितां मन्ये श्रीत्रिपुरमालिनीं देवीं। सर्वज्ञासदनस्योपरि चक्रे विपुले समाकलितगेहाः वन्दे वशिनी मुख्या शक्तिः सिन्दूररेणुशोणरुचः। श्रीसर्वरोगहारिणि चक्रेऽस्मिन् त्रिपुरपूर्विकां सिद्धां वन्दे रहस्य नाम्ना वेद्याभिः शक्तिभिः सदा सेव्यां। वशिनी गृहोपरिष्टात् विंशतिहस्तोन्नते महापीठे। शमयन्तु शत्रुबृन्दं शस्त्राण्यस्त्राणि च आदिदम्पत्योः। शस्त्रसदनोपरिष्टात् वलये वलवैरिरत्नसङ्घटिते कामेश्वरी प्रधानाः कलये देवी समस्तजनवन्द्याः। चक्रेऽत्र सर्वसिद्धिप्रद नामनि सर्वफलदात्री त्रिपुराम्बावतु सततं परापररहस्य योगिनी सेव्या। कामेश्वरी गृहोपरिवलये विविधमनुसम्प्रदायज्ञाः चत्वारो युगनाथा जयन्तु मित्रेश पूर्वका गुरवः। नाथभवनोपरिष्टात् नानारत्नचयमेदुरे पीठे कामेश्याद्या नित्याः कलयन्तु मुदं तिथिस्वरूपिण्यः। नित्या सदनस्योपरि निर्मलमणिनिवह विरचिते धिष्ण्ये कुशलं षडङ्गदेव्यः कलयन्त्वस्माकमुत्तरलनेत्राः। सदनस्योपरितासां सर्वानन्दमयनामके बिन्धौ पञ्चब्रह्माकारां मञ्चं प्रणमामि मणिगणाकीर्णम्। परितो मणिमञ्चस्य प्रलम्बमाना नियन्त्रिता पाशैः मायामयी यवनिका मम दुरितं हरतु मे च कच्छाया। मञ्चस्योपरि लम्बन् मदनी पुन्नागमालिका भरितं हरिगोपमयवितानं हरतादालस्य मनिषमस्माकम्। पर्यङ्कस्य भजामः पादान् बिम्बाम्बुदेन्दुहेमरुचः अजहरिरुद्रेशमयान् अनलासुरमारुतेशकोणस्थान्। फलकं सदाशिवमयं प्रणौमि सिन्दूररेणुकिरणाभम् आरभ्याङ्गेशीनां सदनात् कलितं च रत्नसोपानम्। पट्टोपधानगण्डक चतुष्टयस्फुरितपाटलास्तरणं पर्यङ्कोपरिघटितं पातु चिरं हंसतूलशयनं नः। तस्योपरि निवसन्तं तारुण्यश्रीनिषेवितं सततम् आवृन्तपुल्लहल्लक मरीचिकापुञ्जमञ्जुलच्छायं सिन्दूरशोणवसनं शीतांशुस्तबकचुम्बितकिरीटं कुङ्कुमतिलकमनोहर कुटिलालिकहसितकुमुदबन्धुशिशुं पूर्णेन्दुबिम्बवदनं फुल्लसरोजातलोचनत्रितयं तरलापाङ्गतरङ्गित शफराङ्कणशास्त्रसम्प्रदायार्थं मणिमयकुण्डलपुष्यन् मरीचिकल्लोलमांसलकपोलं विद्रुमसहोदराधर विसृमरस्मितकिशोरसञ्चारम् आमोदिकुसुमशेखरम् आनीलभ्रूलतायुगमनोज्ञं वीटीसौरभवीची द्विगुणितवक्त्रारविन्दसौरभ्यं पाशाङ्कुशेक्षुचाप प्रसवशरस्फुरितकोमलकराब्जं काश्मीरपङ्किलाङ्गं कामेशं मनसि कुर्महे सततम्। तस्याङ्गभुवि निषण्णां तरुणकदम्बप्रसूनकिरणाभां शीतांशुखण्डचूडां सीमन्तन्यस्तसान्द्रसिन्दूराम्। कुङ्कुमललामभास्वन्निटिलां कुटिलतरचिल्लिकायुगलां नालिकतुल्यनयनां नासाञ्चलनटितमौक्तिकाभरणाम् अङ्कुरितमन्दहासाम् अरुणाधरकान्तिविजितबिम्बाभां कस्तूरीमकरीयुत कपोलसङ्क्रान्तकनकताटङ्कां कर्पूरसान्द्रवीटी कबलितवदनारविन्दकमनीयां कम्बुसहोदरकण्ठ प्रलम्बमानाच्च मौक्तिककलापां कल्हारदामकोमल भुजयुगलस्फुरितरत्नकेयूरां करपद्ममूलविलसत् काञ्चनमयकटकवलयसन्दोहां पाणिचतुष्टयविलसत् पाशाङ्कुशपुण्ड्रचापपुष्पास्त्रां कूलङ्कषकुचशिखरां कुङ्कुमकर्दमितरत्नकूर्पासाम् अनुदायादवलग्नाम् अम्बुदशोभासनाभिरोमलतां माणिक्यकचितकाञ्ची मरीचिकाक्रान्तमांसलनितम्बां करभोरुकाण्डयुगलां जङ्घाजितकामजैत्रतूणीरां प्रपदपरिभूतकूर्मां पल्लवसच्चाय पदयुगमनोज्ञां कमलभवकञ्चलोचन किरीटरत्नांशुरञ्जितपदाब्जाम् उन्मस्तकानुकम्पाम् उत्तरलापाङ्गपोषितानङ्गाम् आदिमरसावलम्बाम् अनिदं प्रथमोक्तिवल्लरीकलिकाम् आब्रह्मकीटजननीम् अन्तःकलयामि सुन्दरीमनिशम्। कस्तुक्षितौ पटीयान् वस्तु स्तोतुं शिवाङ्कवास्तव्यम् अस्तु चिरन्तनसुकृतैः प्रस्तुतकाम्याय तन्मम पुरस्तात्। प्रभुसम्मितोक्तिगम्ये परमशिवोत्सङ्गतुङ्गपर्यङ्कं तेजः किञ्चन दिव्यं पुरतो मे भवतु पुण्ड्रकोदण्डम्। मधुरिमभरितशरासं मकरन्दस्पन्दिमार्गणोदारं कैरविणीविटचूडं कैवल्यायास्तु किञ्चन महोनः। अक्षुद्रमिक्षुचापं परोक्षमवलग्नसीमणित्र्यक्षं क्षपयतु मे क्षेमेतरम् उक्षरथ प्रेमपक्ष्मलं तेजः। भृङ्गरुचिसङ्गरकरापाङ्गं शृङ्गारतुङ्गमरुणाङ्गं मङ्गलमभङ्गुरं मे घटयतु गङ्गाधराङ्गसङ्गिमहः। प्रपदजितकूर्ममूर्मिलकर्णं भर्मरुचिनिर्मथनदेहं श्रुतवर्ममर्मशम्भोः किञ्चन नर्म मम शर्म निर्मातु। कालकुरलालिकालिम् अकन्दलविजितालिविधृतमणिवाली मिलतु हृदि पुलिनजगनं बहुलितगलगरलकेलि किमपि महः। कुङ्कुमतिलकितफाला कुरुविन्दच्छाय पाटलुदुकूला करुणापयोधिवेला काचन चित्ते च कास्तु मे लीला। पुष्पन्धयरुचिवेण्यः पुलिनाभोगत्रपाकरश्रोण्यः जीयासुरिक्षुपाण्यः काश्चन कामारिकेलिसाक्षिण्यः। तपनीयां शुकभांसि द्राक्षामाधुर्यनास्तिकवचांसि कतिचन शूचं महांसि क्षपयतु कपालितोषितमनांसि। असितकचमायताक्षं कुसुमशरं कुलमुद्वह कृपार्द्रम् आदिमरसाधिदैवतम् अन्तःकलये हराङ्कवासिमहः। कर्णोपान्ततरङ्गित कटाक्षनिस्पन्दिकण्ठदग्नकृपां कामेश्वराङ्कनिलयां कामपि विद्यां पुरातनीं कलये। अरविन्दकान्त्यरुन्तुद विलोचनद्वन्द्वसुन्दरमुखेन्दुः छन्दः कन्दलमन्दिरम् अन्तःपुरमैन्दुशेखरं वन्दे। बिम्बनिकुरुम्बडम्बर विडम्पकच्चायमम्बरवलग्नं कम्बुगलमम्बुदकचं बिम्बोकं कमपि चुम्बतु मनो मे। कमपि कमनीयरूपं कलयाम्यन्तः कदम्बकुसुमाढ्यं चम्पकरुचिरसुवेशैः सम्पादितकान्ति अलङ्कृतदिगन्तम्। शम्पारुचिभरगर्हा सम्पादककान्तिकवचितदिगन्तं सिद्धान्तं निगमानां शुद्धान्तं किमपि शूलिनः कलये। उद्यद्दिनकरशोणान् उत्पलबन्धुस्तनन्धया पीठान् करकलितपुण्ड्रचापान् कलये कानपि कपर्दिनः प्राणान्। रशनालसज्जघनया रसना जीवातु चापभासुरया घ्राणायुष्करशरया घ्रातं चित्तं कयापि वासनया। सरसिजसहयुध्वदृशा शम्पालतिकासनाभिविग्रहया भासा कयापि चेतः नासामनिशोभिवदनया भरितम्। नवयावकाभसि च यान्वितया गजयानया दया परया धृतयामिनीशकलया धिया कयापि क्षतामया हि वयम्। अलमलमकुसुमबाणैः अबिम्बशोणैरपुण्ड्रकोदण्डैः अकुमुदबान्धवचूडैः अन्यैरिह जगति दैवतं मन्यैः। कुवलयसदृक्षनयनैः कुलगिरिकूटस्थबन्धुकुचभारैः करुणास्पन्दिकटाक्षैः कवचितचित्तोऽस्मि कतिपयैः कुतुकैः। नतजनसुलभाय नमो नाळीकसनाभिलोचनाय नमः। नन्दितगिरिशाय नमो महसे नवनीपपाटलाय नमः। कादम्बकुसुमधाम्ने कायच्छायाकणायितार्यम्णे सीम्ने चिरन्तनगिरां भूम्ने कस्मैचिदादधे प्रणतिम्। कुटिलकबरीभरेभ्यः कुङ्कुमसब्रह्मचारिकिरणेभ्यः कूलङ्कषस्तनेभ्यः कूर्मः प्रणतिं कुलाद्रिकुतुकेभ्यः। कोकनदशोणचरणात् कोमलकुरलालिविजितशैवालात् उत्पलसुगन्धिनयनात् उररीकुर्मोण देवतामन्याम्। आपाटलाधराणाम् आनीलस्निग्धबर्बरकचानाम् आम्नाय जीवनानाम् आकूतानां हरस्य दासोऽस्मि। पुङ्खितविलासहासस्फुरितासु पुराहिताङ्कनिलयासु मग्नं मनो मदीयं। कास्वपि कामारि जीवनाडीषु। ललिता पातु शिरो मे ललाटमम्बा च मधुमती रूपा भ्रूयुग्मं च भवानी पुष्पशरा पातु लोचनद्वन्द्वम्। पायान्नासाम्बाला सुभगा दन्तांश्च सुन्दरी जिह्वाम् अधरोष्टमादिशक्तिः चक्रेशी पातु मे चिरं चिबुकम्। कामेश्वरी च कर्णौ कामाक्षी पातु गण्डयोर्युगलम् शृङ्गारनायिका व्यात्वदनं सिंहासनेश्वरी च गलम्। स्कन्दप्रसूश्च पातु स्कन्धौ बाहू च पाटलाङ्गी मे पाणी च पद्मनिलया पायादनिशं नखावलीर्विजया। कोदण्डिनी च वक्षः कुक्षिं चाव्यात्कुलाचलतनूजा कल्याणी च वलग्नं कटिं च पायात् कलाधरशिखण्डा। ऊरुद्वयं च पायातु मा मृडानी च जानुनी रक्षेत् जङ्घे च षोडशी मे पायात् पादौ च पाशसृणिहस्ता। प्रातः पातु परामां मध्याह्ने पातु मणिगृहादीशा शर्वाण्यवतु च सायं पायाद्रात्रौ च भैरवी साक्षात्। भार्यां रक्षतु गौरी पायात् पुत्रांश्च बिन्दुगृहपीठा श्रीविद्या च यशो मे शीलं चाव्याश्चिरं महाराज्ञी। पवनमयी पावकमयी क्षोणीमयी गगनमयी कृपीटमयी रविमयी शशिमयी दिङ्मयी समयमयी प्राणमयी शिवे पाहि। कालिकपालिनि शूलिनि भैरवि मातङ्गि पञ्चमी त्रिपुरे वाग्देवि विन्ध्यवासिनी बाले भुवनेशि पालय चिरं माम्। अभिनवसिन्दूराभाम् अम्ब त्वां चिन्तयन्ति ये हृदये उपरि निपतन्ति तेषाम् उत्पलनयना कटाक्षकल्लोलाः। वर्गाष्टकमिलिताभिः वशिनी मुख्याभिरावृतां भवतीं चिन्तयतां सितवर्णां वाचो निर्यान्त्ययत्नतो वदनात्। कनकशलाका गौरीं कर्णव्यालोलकुण्डलद्वितयां प्रहसितमुखीं च भवतीं ध्यायन्तो ये त एव भूदनदाः। शीर्षाम्भोरुहमध्ये शीतलपीयूषवर्षिणीं भवतीम् अनुदिनमनुचिन्तयताम् आयुष्यं भवति पुष्कलमवन्यां। मधुरस्मितां मदारुणनयनां मातङ्गकुम्भवक्षोजां चन्द्रावतंसिनीं त्वां सविधे पश्यन्ति सुकृतिनः केचित्। ललितायास्तव रत्नं ललितपदाभिः प्रणीतमार्याभिः प्रतिदिनमवनौ पठतां फलानि वक्तुं प्रगल्भते सैव। सदसदनुग्रहनिग्रह गृहीतमुनिविग्रहो भगवान् सर्वासामुपनिषदां दुर्वासा जयति देशिकः प्रथमः। इति श्रीमहर्षि दुर्वासः प्रणीतं श्रीललितास्तवरत्नं सम्पूर्णम्।